सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन्नमस्ते। ದಶಕ 58 58 दावाग्निमोक्षादिवर्णनम्। त्वयि विहरणलोले बालजालैः प्रलम्ब प्रमथनसविलम्बे धेनव स्वैरचाराः। तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनमैषी काख्यमीशां बभूवुः। अनधिगतनिदाघ क्रौर्यवृन्दावनान्तात् बहिरिदाः काननं धेनवस्ताः। तव विरहविषण्णा ऊष्मल ग्रीष्मताप प्रसरविसरदम्भ स्याकुलां स्तम्भमापुः। तदनु सहसहायैर्दूरमन्विष्य शौरे गलितसरणिमुञ्जारण्य सञ्जातखेदम्। पशुकुलमभिवीक्ष्य क्षिप्रमाने तुमारात् त्वयि गतवती सर्वतोऽग्निर्जृम्भे। सकलहरितिदीप्ते घोरभाङ्कारभीमे शिखिनि विहतमार्गा अर्धदग्धा इवार्ताः। अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम्। अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु। क्वनुदवदहनोऽसौ कुत्र मुञ्जाटवीसा सपदि ववृतिरेते हन्त भाण्डीरदेशे। जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः। पुनरपि विपिनान्ते प्राचरः पाटलादि प्रसवनिकरमात्र ग्राह्यघर्मानुभावे। त्वयि विमुखमिवोच्चैस्तापभारं वहन्तं तव भजन वदन्तः पङ्कमुच्छोषयन्तम्। तव भुजवदुदञ्चद् भूरि तेजः प्रवाहं तपसमयमनैशीर्यामुनेषु स्थलेषु। तदनुजलदजालैस्त्वद्वपुस्तुल्यभाभिः विकसदमलविद्युत्पीतवासो विलासैः। सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः। कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेका काकुभिस्तोत्रकारी। स्फुटकुटजकदम्ब स्तोमपुष्पाञ्जलिं च प्रविदधनुभेजे देवगोवर्धनोऽसौ। अथ शरदमुपेतां तां भव भक्तचेतो विमलसलिलपूरां मानयन् काननेषु। तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम्। नारायण अखिल गुरो भगवन्।